सर्वेभ्यो नमो नमः। इदानीं समासस्य उपरि व्याख्यानं प्रचलति। तत्र अव्ययीभावसमासस्य उपरि व्याख्यानं जातम् अद्यतः तत्पुरुषसमासस्य उपरि व्याख्यानम् आरम्भं भविष्यति। तत्र सर्वप्रथमं सूत्रं वर्तते तत्पुरुषः। अस्य अधिकारः सत्सूत्रस्य मध्ये अधिकारसूत्रमिदं। तत्र अस्य अधिकारो गच्छति शेषो बहुव्रीहि सूत्रतः प्राक् अस्य तत्पुरुषः इत्यस्य अधिकारो गच्छति। तत्पुरुषः इति सूत्रस्य अधिकारी येऽपि समासविधयः आगच्छन्ति तेन तैः सर्वैः अपि तत्पुरुषसंज्ञा विधीयते इति। अग्रे सूत्रं वर्तते द्विगुश्च इदं तर्हि यत्र द्विगुरपि तत्पुरुषसंज्ञा स्यात् इति अस्य सूत्रस्य वृत्तिः वर्तते। एवञ्च इदं सूत्रं तर्हि यत्र यत् द्विगुसमासः भवति तस्य तत्पुरुषसंज्ञा भवति। तर्हि यत्र भाष्यकारः वदति इदं सूत्रं त्यक्तुं शक्यं यतोहि अस्य सूत्रस्य त्यागः शक्यते। तर्हि अत्र तस्मात् यत् द्विगुश्चेति सूत्रं वर्तते तस्य त्यागं कर्तुं शक्यते यतोहि त्यक्तुं शक्यते। कथं यतोहि यत्र संख्या पूर्व द्विगुश्चेति पठित्वा चकार बलेन संज्ञा द्वय समावेशस्य सुवचत्वात् अर्थात् अत्र द्विगुश्चेति सूत्रं न पठिते अपि तु संख्या पूर्व द्विगु एकं सूत्रं वर्तते तत्र तत्पुरुषसमासस्यैव तत्र चकारः किं तत्र संख्या पूर्व द्विगुश्चेति सूत्रं कृत्वा चकार बलेन संज्ञा द्वय समावेशस्य सुवचत्वात् तस्मात् संज्ञा द्वय समावेशः भवति। तेन अत्र यदि द्विगुश्चेति सूत्रं न यत्र यदि द्विगुश्चेति सूत्रं भगवता पाणिना न स्वीक्रियते तथापि संज्ञा द्विगु समासस्य तत्पुरुष संज्ञा स्यात् तस्मात् अतएव द्विगुश्चेति सूत्रं त्यक्तुं शक्यं। तर्हि उच्यते अत्र प्रयोजनं किम् अस्ति तो द्विगु तत्पुरुष संज्ञा यत् कृतं तस्य प्रयोजनं किम् अस्ति तर्हि अत्र समासान्तः प्रयोजनं पञ्चराजम् अत्र समासान्तः प्रत्ययेव अत्र प्रयोजनं वर्तते। तर्हि पञ्चराजम् इत्यत्र किं भवति पंचानां राज्ञां समाहारः इति पञ्चराजम् इत्यत्र पञ्चराजम् इति भवति। तस्मात् अत्र किं संख्या तद्धातोत्तरपद समाहारे च इत्यनेन किं भवति अत्र द्विगु समासः भवति। तस्य तत् किं भवति तत्पुरुषसंज्ञा भवति। अतएव राजाः सखिभ्यश्च इत्यनेन किं भवति अत्र टच् भवति यतोहि तत्पुरुष समासः वर्तते अत्र पंचराजमिति तेन अत्र टच् प्रत्ययः भवति एवञ्च पंचराजमिति सुवादितस्य अङ्कृते सति पंचराजमिति भवति। एवञ्च अत्र संख्या किं वर्तते तस्मात् द्विगुसंज्ञा भवति एवञ्च संख्या पूर्व तस्मात् अत्र द्विगुश्चेति सूत्रं त्यक्तुं शक्यं वर्तते। अग्रे किं सूत्रमिति वदतु भो। अग्रे सूत्रं वर्तते द्वितीया स्थितातीतबन्धितगतात्यस्तप्राप्ता पञ्चैः। अस्य वृत्तिः वर्तते द्वितीयान्तं स्थितादिप्रतीकैः सहवासमस्ति सतत्पुरुषः। अस्य अर्थः वर्तते द्वितीयान्ताभिन्नं सुबन्तं स्थिताद्यन्यतं प्रकृतिक् यत् सुप्तन्तैः सहवासमस्ति स च तत्पुरुषः। अस्य उदाहरणं वर्तते कृष्णं स्मृतौ कृष्णरेतौ। अत्र कृष्ण अंशसु इत्यत्र द्वितीयान्ताभिन्नं सुबन्तं कृष्ण अमिति तत् स्थिताद्यन्यतं प्रकृतिक् यत् स्थित प्रकृति स्थित सु इत्यत्र सु तदन्तं स्थित सु तेन सह समस्यते। तर्हि अत्र कृष्ण अंशृत्सु अत्र समासो भवति। समासत्वात् कृत् तद्धित् समासश्च अनेन प्रातिपदिकसंज्ञा भवति। सुपो धातु प्रातिपदिकयो अनेन सुबलुके कृष्ण स्थित इति भवति। अथ च अनेन न्यायेन अस्य पुनः प्रातिपदिकसंज्ञा भवति। सुआगच्छेत् तस्य ऋत्विसर्गे कृष्णस्थितः इति प्रयोगो भवति। अथ च अतीत दुःखम् अतीतो दुःखातीत अत्रापि द्वितीयान्ताभिन्नं सुबन्तं दुःखमिति समर्थ प्रकृतिक समर्थ स्थिताद्यन्यत प्रकृतिक सुप अतीत सु इत्यत्र सु
तदन्त अतीत्सु तेन सह समस्यते अतः पूर्वत प्राकृतिकसंज्ञा सुबुलुक पुनश्च अनेन प्राकृतिकसंज्ञा अत्य सुवागच्छति तस्य दुःखमतीता इति भवति। अतीत पतित स्वर्गात् पतितः स्वर्गं पतितः स्वर्गपतितः कूपं पतितः कूपपतितः अत्य गत ग्रामं गतः ग्राम गतः ग्राम गतः आत्यस्त ग्रामात्यस्तः सुखं प्राप्तः सुख प्राप्तः दुःखमापन्नः दुःखापन्नः इत्यादयः प्रयोगाः अपि भवन्ति। अत्रापि एकं वार्तिकं वर्तते गम्यादीनाम् उपसंख्यानम्। अस्य अर्थः वर्तते अत्र द्वितीयान्ताभिन्नं सुबन्तं गम्याद्यन्यतं प्रकृतिकैः समर्थैः सुबन्तैः सहवासमस्यते सति तत्पुरुषः। तर्हि ग्रामं गमि ग्रामं गमि अत्र द्वितीयान्ताभिन्नं सुबन्तं ग्राममिति समर्थ गम्याद्यन्यतं प्रकृतिषु गमिषु इत्यत्रसु तदन्तैः तेन सह समस्यते अतः अत्र समासो भवति ग्रामं भूमि इत्यस्य प्रयोगो भवति। अग्रे सूत्रम् अग्रे सूत्रं वर्तते स्वयमित्येन। अत्र स्वयं इति द्वितीयान्ताभिन्नं स्वयं अत्र स्वयमित्यव्ययं कान्त प्रकृतिके तत्प्रत्यान्त प्रकृतिकेन समर्थेन सुबन्तेन सह समस्यते स तत्पुरुषः इति स्वयमित्येन इत्यस्य किं वर्तते अर्थार्थे। अत्रापि एका पंक्ति वर्तते द्वितीया इति न सम्बध्यते अयोग्यत्वात्। यतो यत्र स्वयं इत्यनेन साकं द्वितीया सितात् इत्यनेन द्वितीयानुवृत्तिं कृत्वा द्वितीया इति न सम्बध्यते। यतो यत्र द्वितीयाया सम्बन्धः योग्यः नास्ति अयोग्यः वर्तते। तस्मात् यतो यत्र स्वयम् इति अव्ययं वर्तते तस्मात् तस्मात् अत्र कर्तृशक्ति प्रधानतया तृतीयैव उचितत्वात् किम् अत्र द्वितीया इति न सम्बध्यते इति बालमनोरमाकारः अपि वदति तत्र स्पष्टं वर्तते। एवञ्च अग्रे वर्तते किम् अत्र उदाहरणं वर्तते किम् स्वयंकृतस्यापत्यं स्वायंकृतिः। अत्र किं स्वयं इति अव्ययं वर्तते तस्य तप्रत्यान्त प्रकृतिकेन समर्थेन सुबन्तेन कृत इत्यनेन साकं किं भवति स्वयं कृत सुस्वयम् इति वर्तते तत्र समासः भवति। एवञ्च पूर्वप्रयोगे कृते सति स्वयं कृत इति भवति। एवञ्च अत्र स्वयं कृत इत्यस्मात् किं भवति एवञ्च प्रत्ययः भवति पुनः तर्हि एवञ्च आद्यच कृते सति स्वयं कृतिः इति सिद्ध्यति। एवञ्च अग्रे सूत्रं वर्तते खट्वाक्षेपे। अस्य अर्थः वर्तते खट्वा प्रकृतिकं द्वितीयान्तं समर्थ तान्तप्रकृतिकेन सुबन्तेन सह समस्यते निन्दायाम्। यत्र अयं समासः नित्यसमासः वर्तते। तर्हि यत्र विग्रहो अयं समासः भवति तर्हि खट्वा अवरोधसु इत्यवस्था इत्यस्मिन् अलौकिक विग्रहे समासो भवति। एतत् खट्वा प्रकृतिकं द्वितीयान्तं खट्वा इति समर्थ तान्तप्रकृतिकेन सुबन्तेन अवरोधसु इत्यनेन समस्यते। तर्हि यत्र खट्वावरोधो इति समासो भवति। समासत्वात् प्रातिसंज्ञा प्रातिपदिकता सुबलोक पुनश्च अनेन प्रातिसंज्ञा सुवागच्छति तर्हि खट्वावरोधः सुवागच्छति तस्य ऋतुसर्गे खट्वावरोधः इति भवति। अत्र वाक्येन निन्दा नावगम्यते यतोहि खट्वावरोधः इत्यस्य गृहस्थजीवने खट्वावरोधम् अर्थात् खट्वा उपरि उपवेशनं निन्दायां नास्ति तत्तु सामान्यं वर्तते। किन्तु यत् ब्रह्मचारिणां कृते खट्वावरोधनं
निन्दाबोधकं वर्तते तस्मात् तत्र निन्दा वर्तते अतः अकृत्वावरोधो जागरणः योगो भवति। अग्रे सूत्रमर्थे सामेति अस्य अर्थार्थे सामेत्यविरक्तान्त प्रत्यांत प्रकृतिकेन समर्थेन सुबन्तेन सह समस्यते स तत्पुरुषः विकल्पेन। तर्हि अत्र सामीकृतमित्यत्र सामित्यविवर्ते तस्य प्रत्यांत प्रकृतिकेन समर्थेन सुबन्तेन कृत सु इत्यनेन साकं किं भवति समासः भवति एवं च स तत्पुरुषः भवति तर्हि सामित्यमिति सिद्ध्यति। अग्रे किं सूत्रमिति वदतु भो। अग्रे सूत्रं वर्तते स्वयं नहीं अत्र काला तेन इत्येव अर्थात् कालवाचकं सुबन्तं क्तान्तप्रकृतेन सुबन्तेन सह समस्यते स तत्पुरुषः। तर्हि अत्र उदाहरणं वर्तते मासप्रमितः प्रतिपच्चन्द्रः अर्थात् तत्र मासस्य प्रतिपदायाः यः चन्द्रः वर्तते तं मासं परिच्छेत्तुम् आरब्धवान्। तर्हि अत्र कालवाचक मास इति कालवाचकं वर्तते कालवाचकं द्वितीयान्तं वर्तते मास इति समर्थ अक्तान्तप्रकृतिकेन सुबन्तेन प्रमित्सु इत्यनेन समस्यते। तत्र समासः समासतः परिसंज्ञा प्रातिपदिकत्वा सुब्लुक् इत्यादि कृते सति मासप्रमिता इति भवति। अस्य अत्र पङ्क्तिः वर्तते अनत्यन्तसंयोगार्थं वचनं यतोहि अत्र जिज्ञासा भवति अग्रिमं सूत्रं वर्तते अत्यन्तसंयोगे च तेनैव अत्र कालवाचकेन सह समासः सिद्धः एव। त्रये अत्र इदं सूत्रं किमर्थम् अर्थात् व्यर्थं सद् ज्ञापयति इदं सूत्रम् अनत्यन्तसंयोगार्थं वर्तते यतोहि उत्तरसूत्रे अत्यन्तसंयोगे उत्तरसूत्रेण समासः भवत्येव। तर्हि तेन शिष्यं यत् अनत्यन्तसंयोगार्थे अनत्यन्तसंयोगः तस्य अनेन द्वितीयः समासो भवति। अथ च अत्र मासप्रमिता अत्र अत्यन्तसंयोगो नास्ति यतोहि प्रतिपदायाः यः चन्द्रमा वर्तते सः प्रतिपदायामेव भवति द्वितीयायां तु द्वितीयायाः चन्द्रमा भिन्नः भवति अतः स मासस्य एकदेशे प्रतिपदायामेव प्रतिपदायां वर्तते हि अत्यन्तसंयोगो नास्ति अपि तु अनत्यन्तसंयोगो वर्तते तस्मात् तत्र समासो भवति। अथ च अत्यन्तसंयोगे मुहूर्तं सुखम् इत्यादौ तु अत्यन्तसंयोगे तेन भवति यतोहि मुहूर्तं सुखम् अर्थात् एकं मुहूर्तं कस्यचिदपि सुखं वर्तते त्रये मुहूर्तं व्याप्य तत्र सुखं वर्तते अतः तत्र अत्यन्तसंयोगो वर्तते। तद् अग्रे सूत्रे आगच्छति तद् भवान् वदतु। सम्यक्। अग्रे सूत्रं वर्तते अत्यन्तसंयोगे च अत्रापि काला इति आगच्छति काला इत्यनेन एवं च संयुक्तेन तेन इत्यस्यापि अनुवृत्तिः आगच्छति। तर्हि सूत्रस्य अर्थः भवति अत्यन्तसंयोगे अर्थे विद्यमानं कालवाचकं सुबन्तं प्रत्यांत प्रकृतिकेन समर्थेन सुबन्तेन सह समस्यते स तत्पुरुषः विकल्पेन सह वा समस्यते स तत्पुरुषः। तर्हि अत्र मुहूर्तं सुखं मुहूर्तसुखम् अत्र अक्तान्तार्थं आगच्छति भो अक्तान्तार्थं वर्तते न अक्तान्त प्रत्यय भिन्नार्थः तर्हि समर्थेन सह तस्मात् अत्र किमपि त्रुटिः जाता वर्तते तस्मात् पुनः अत्र अक्तान्तार्थं वचनं वर्तते अत्यन्तसंयोगे च। तस्मात् अत्र किं भवति अर्थः भवति यतोहि कालवाचि अत्यंत संयोगे अर्थे विद्यमानं कालवाचि प्रकृतिकं समर्थं सुबन्तं कालवाचि प्रकृतिकं सुबन्तं समर्थेन सुबन्तेन सह समस्यते सह वा समस्यते स तत्पुरुषः इति। तर्हि मुहूर्तं सुखं मुहूर्तसुखम् इत्यत्र यतोहि कालवाचि प्रकृतिक अत्यंत संयोगे अर्थे विद्यमानं वर्तते मुहूर्तम् इति एवं च कालवाचि सुबन्तं वर्तते मुहूर्तम् इति तस्य सुख सु इत्यनेन साकं किं भवति समासः भवति समर्थ सुबन्तेन साकं तस्मात् मुहूर्तं सुखमिति मुहूर्त सुखमिति भवति। अग्रे वदतु भो। अग्रे सूत्रं वर्तते तृतीया तत्कृतार्थेन गुणवचनेन अस्य अर्थः अत्र वाक्यद्वयं वर्तते तत्कृतार्थेन अस्य अर्थ शब्दो अत्र भिन्नमपि वर्तते तर्हि अस्य अत्र वाक्यद्वयं भवति तृतीयान्तार्थकृत गुणवचन प्रकृतिकं प्रकृतिकेन सुबन्तेन समर्थेन सह वा समस्यते अथ च तृतीयान्तम् अर्थेन सह वा समस्यते। तर्हि अत्र गुणवचनेन अर्थ शब्देन तृतीयान्तार्थकृत गुणवचनस्य उदाहरणं वर्तते संकुलया खण्डः संकुला खण्डः। तर्हि अत्र
संकुलया खण्डः अत्र तृतीयान्तं संकुलाचा इति तृतीयान्तार्थकृत तर्हि संकुलया एव खण्डं कृतं वर्तते सोपान इत्यादेः। तर्हि अत्र संकुलया खण्डमत्र तृतीयान्तार्थकृत गुणवचनं खण्डसु गुणवचनं खण्डयिषु खण्ड इति तत्प्रकृतिकं सुबन्तं खण्डसु इति तेन सह समस्यते। अतः अत्र समासो भवति समासत्वात् प्रातिसंज्ञा पूर्ववत् सुलोक इत्यादि कृते सति पुनः स्वागच्छति तस्य संकुलया खण्ड इति भवति। विकल्पेन कृते यदा समासो न भवति तदा संकुलया खण्ड इति प्रयोगो भवत्येव। अथ च अर्थ इत्यस्य उदाहरणं वर्तते धान्येनार्थो धान्यार्थः। अत्र तृतीयान्तं धान्येन इति अर्थप्रकृतिकं समर्थं यत् अर्थसु इत्यत्र सु तदन्तम् अर्थसु इति तेन सह समस्यते। तत् समासो समस्ततात् प्रातिसंज्ञा सुलोक इत्यादि कृते सति पुनः प्राथमिक संज्ञा भवति सु आगच्छति तस्य धान्यार्थः इति भवति। अग्रे सूत्रं वदति तत्कृति किं लुप्त तृतीयान्त। आम् तत्कृति इति किं तर्हि अक्षराकार अत्र तृतीयान्तार्थकृत गुणवचनं नास्ति। यतोहि अत्र अक्षराकारत्वं नास्ति। अत्र किञ्चित् अन्येन पत्थर इत्यादिकेन तत्र कारत्वं वर्तते न तु अक्षर काष्ठे इत्यादिना तत्र कारत्वं वर्तते। तत्र अक्षराकारत्वं नास्ति अपि तु तत्र अकि सम्बन्धि कारत्वं वर्तते। अक्षरा एव कारत्वं तत्र कृतं नास्ति। अतः अत्र समासो न भवति। तस्मात् अक्षराकारे इति वाक्यमेव भवति। अग्रे वदतु भो। अग्रे किमपि तेन दात्रेण अग्रे सूत्रं वर्तते पूर्ण सदृश समोनार्थकलः निपुण मिश्र लक्षणैः। तर्हि अत्र तृतीयान्तम् एतैः प्रागवत् अस्य अर्थार्थे तृतीयान्ता भिन्नं सुबन्तं पूर्ण सदृश समोनार्थकलः निपुण मिश्र लक्षण इत्येतनेन प्रतीकैः समर्थैः सुबन्तैः सह वा समस्यते स तत्पुरुषः इति। पुनः एकवारम् अर्थं वदामि। तृतीयान्ता भिन्नं सुबन्तं पूर्ण सदृश समोनार्थकलः निपुण मिश्र लक्षण इत्येतनेन प्रतीकैः सुबन्तैः सह वा समस्यते स तत्पुरुषः। तर्हि अत्र मास पूरा इत्यत्र मासे तर्हि अत्र मासेन पूरा मास पूरा इत्यत्र तृतीयान्ता भिन्नं सुबन्तं वर्तते मासिता इति तेन साकं पूरित्यस्य समासः वर्तते। मासेन पूरा मास पूरा इति भवति। मातृसदृश इत्यत्र मात्रा सदृश पितृसमा ऊनाते मासेन ऊनं मासोनं एवञ्च माश विकलं माशेन विकलं माश विकलं वाचाकलः वाक्कलः एवञ्च आचार्य निपुण गुणेन मिश्र एवञ्च आचार्यलक्षण इति आचारलक्षण इति वर्तते। एवञ्च तर्हि अत्र वदते उच्यते यदत्र मिश्रग्रहणं वर्तते सोपसर्गस्य ग्रहणं वर्तते। तो यत्र मिश्रग्रहणे उपसर्गस्यापि ग्रहणं भवति। सोपसर्गस्य मिश्रग्रहणस्य मिश्रशब्दस्य ग्रहणं तस्मात् सोपसर्गस्य मिश्रशब्दस्य ग्रहणं भवति। कथं तर्हि अत्र मिश्रं चानुपसर्गमासन्धौ इत्यत्र अनुपसर्गग्रहणात् ज्ञायते यद् मिश्रशब्दस्य सोपसर्गक मिश्रशब्दस्य अत्र मिश्रशब्देन ग्रहणं भवति। अतएव गुणसम्मिश्राधानः इत्यत्र गुणेन सम्मिश्राधानः इति गुणसम्मिश्राधानः इति समासः भवति। एवञ्च अवरस्योपसंख्यानम् इति अस्यैव सूत्रे अस्मिन् सूत्रे वार्तिकं वर्तते। यतोहि तृतीयान्ता भिन्नं सुबन्तम् अवरशब्दप्रकृतिकेन अत्र वर्तते गुणसम्मिश्राधानः इति भवतः विचारः कृतः। तस्मात् गुणेन गुणसम्मिश्रा इत्यत्र समिति सोपसर्गक मिश्रशब्दार्थे गुणसम्मिश्राधानः अत्र कथं समासे तो समास प्रत्ययविधेय तदन्त विधेय निषेधः भवति। मिश्रान्त शब्दस्य तु समासो भवति न। तर्हि तत्र कथं गुणसम्मिश्राधानः अत्र कथं समासः इति जिज्ञासायामेव तत्र पङ्क्तिः वर्तते। मिश्रशब्दस्य सोपसर्गस्य आम् तत्र उपसर्गपूर्वक मिश्रशब्दस्य ग्रहणं भवति। तर्हि तत्र आम् तत्र भवन्तं धन्यवादः मम या
त्रुटिः वर्तते तस्य भवान् वदति आम् धन्यवादः। अग्रे वर्ते अवरस्योपसंख्यानमिति वार्तिकम् तत्र मासे नावरो मासावर अत्र अवरस्योपसंख्यानमिति वार्तिकस्य अर्थार्थे तृतीयान्ता भिन्नं सुबन्तम् और शब्द प्रतिदिगेन समर्थेन सुबन्तेन सह वासमसते सतत पुरुषः तस्मात् तत्र मासे नावरो मासावर इत्यत्र तृतीयान्ता भिन्नं सुबन्तं वर्ते मासट्टा इति तस्य अर्शब्द प्रतिदिगेन समर्थेन सुबन्तेन अवरसुत्तेन साकं समासः भवति तस्मात् मासे नावरो मासावर इति भवति। अग्रे किं सूत्रमिति वदतु भो। सर्वेभ्यो नमो नमः।